ओम श्री गणेशाय नमः। अथ श्री गणेश मानस पूजा स्तोत्र। वात्सल्य भाजन मगाधिप कन्यकाया मात्सर्य शून्य हृदयैर्भुवि भावनीय। प्रत्योह जात विनिपातन लब्ध वर्ण मत्योर्जितं हृदि भजामि गणादिनाथ। आवाहयामि गणनाथ मुमा महेश सर्वस्वभूतमपनीत दुरंतराय। योगीन्द्र मानस सरो रुहंस विकास लीला विशेष चतुर निगमांतनिष्ठ। माणिक्य मंजुल मरीचि मनोज्ञ पार्श्व सांद्री भवन मरकता वलि में चकाभ। मुक्तामणि प्रकर में दुरितांतराल रत्नासनम तव हृदा परिकल्पयामि। गंगादि पुण्य सरितां परिपोत तीर्थे पाद्यं तवाद्यवधि शून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घ गुणाभिराम प्रत्योह वारण सुवारण वक्त्र तुभ्यं। प्रत्याहृतेरखिल पुण्य सरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं। सूक्तादि मंत्र निवहे रविमंत्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र। आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते। आनन्द निर्भरमनाश्चुलुकी कृताक्षः किं वा भवामि सफली कृत पुण्य जन्मा। कस्तूरिका घुगुम घुमिकृत चंदनानि दिव्यं दुकूल युगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जाति सुचंपक सरोरुह कुंदमल्ली बिल्वादिभिर्बहुविधे ऋतरैश्च पुष्पैः। त्वामर्चयन्नमर संहित सेव्यमान आराध भजामि तु कदा कृतकृत्य भावम्। स्वामिन् ददाम्यगरु गुग्गुल चंदनानि धूपान् सुगंध भरितान् शिवसूनवेते। आज्जल्पुतामल सुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीय दीपं। चोष्यैश्च भक्ष्य निवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वय विघ्नहन्तः। कर्पूरदीप निवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पांजलिं प्रचुरयामि सुवर्ण पुष्पे सन्मंत्र पुष्पमपि च प्रतिपादयामि। सर्वोपचार पनिवहांश्च समर्पयामि। स्वामिन् गणाधिप समुद्धर मां भवाब्धे। नारोग्यमद्य कलयेन च भोग्यजातम् भाग्यं न वा विषयलं पटता निदानम्। वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपति मानस पूजनं यः
कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जात विनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणादिनाथ आवाहयामि गणनाथ मुमा महेश सर्वस्वभूतमपनीत दुरन्तराय योगीन्द्रमानस सरो रुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ माणिक्यमञ्जुल मरीचिमनोज्ञ पार्श्व सांद्री भवन मरकता वलिमे चकाभ मुक्तामणि प्रकरमे दुरितांतराल रत्नासनं तव हृदा परिकल्पयामि गंगादि पुण्य सरितां परिपोततीर्थे पाद्यं तवाद्यवधि शून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घ गुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्यं प्रत्याहृतेरखिल पुण्य सरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं सूक्तादिमन्त्र निवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफली कृतपुण्यजन्मा कस्तूरिका घुगुम घुमिकृत चन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध्भजामि तु कदा कृतकृत्यभावम् स्वामिने ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्जल्पुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्नम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातम् भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्ता
इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरो रुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकता वलिमे चकाभ मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारणवक्त्रतुभ्यम् प्रत्याहृतेरखिल पुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं सूक्तादिमन्त्रनिवह रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफली कृतपुण्यजन्मा कस्तूरिका घुगुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यम् यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधे ऋतरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्य भावं स्वामिने ददाम्यगरु गुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम् चोस्यैश्च भक्ष्यनिवहैश्चकरं वितं ते भोज्यं ददामि गणनायकदिव्यमन्नम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर
उद्धर भवाम्बुनिधेर्दुरन्ता इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमा महेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरो रुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमर्कता वलिमे चकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपोततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारणवक्त्रतुभ्यं प्रत्याहृतेरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुगुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्यभावं स्वामिने ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्जल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्नम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलये न च भोग्यजातम् भाग्यं न वा विषयलं पटता निदानं
वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्रभवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरो रुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमर्कता वलिमे चकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारणवक्त्रतुभ्यं प्रत्याहृतेरखिल पुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुघुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्यभावं स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्जल्पुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्नम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलये न च भोग्यजातं
भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलं भयन मां स्वामिन् समुद्दर भवाम्बुनिधेर्दुरन्ता इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जात विनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमा महेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरो रुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमर्कता वलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपोततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्यं प्रत्याहृतेरखिल पुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुघुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध् भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्जल्पुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्नम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि
स्वामिन् गणाधिप समुद्धर मां भवाब्दे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्मभयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जात विनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथ मुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानस सरो रुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ माणिक्यमञ्जुल मरीचिमनोज्ञ पार्श्व सान्द्री भवन मरकता वलिमे चकाभ मुक्तामणि प्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्यं प्रत्याहृतेरखिल पुण्य सरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं सूक्तादिमन्त्र निवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुगुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यम् यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्यभावम् स्वामिने ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्जल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्नम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि
सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन गणाधिप समुद्धर मां भवाब्दे नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन समुद्धर भवाम्बुनिधेर्दुरन्ता इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरो रुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमर्कता वलिमे चकाभ मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारणवक्त्रतुभ्यं प्रत्याहृतेरखिल पुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुगुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यम् यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्यभावं स्वामिने ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्जल्पुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्चकरं वितं ते भोज्यं ददामि गणनायकदिव्यमन्नम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः
सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्दे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्मभयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरो रुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञ पार्श्व सान्द्रीभवनमरकता वलिमे चकाभ मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारणवक्त्रतुभ्यम् प्रत्याहृतेरखिल पुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुगुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यम् यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्य भावं स्वामिने ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आजल्पुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्नम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं
पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातम् भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरो रुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमर्कता वलिमे चकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारणवक्त्रतुभ्यं प्रत्याहृतेरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुगुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध् भजामि तु कदा कृतकृत्यभावं स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्जल्पुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्नम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं
नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलयेन च भोग्यजातम् भाग्यं न वा विषयलं पटता निदानम् वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः।